పైన జరిగితే కానీ వీడియో రాదు. शान्ते सर्वमनोहरे सरस्वती सदावत्याय करोमि रक्षणं नमो नमो जगन्मात्रे जगन्नाथ्ये नमस्तुभ्यं जगन्मातर् नमोऽस्तुते जय हो Velho de vir, tu um teu lá. कृपया देवी परमेशि प्रसीद मे अभीष्टदाना देवेशि चतुराननवल्लभे विद्यां देहि धनं देहि यशो देहि शुभां मतिं देहि लक्ष्मीं शुभां मातां भारती चरणरत्नयुग्मं पङ्कजैः पूजयित्वा कनककमलमालां कण्ठदेशेऽर्पयित्वा शिरसि विनिहितोऽयं रत्नपुष्पाञ्जलिस्ते हृदयकमलमध्ये हर्षवर्षं धनोतु एषा भक्त्या तव विरचिता या मया देवी पूजा श्रीकृत्यै सपदि सकलान् मे पराधान् क्षमस्व न्यूनं यत्तव करुणया पूर्णमामेतु सद्यः सानन्दं मे हृदयकमले तेऽस्तु नित्यं निवासः नमस्ते शारदा देवी काश्मीरपुरवासिनी त्वामहं प्रार्थये नित्यं विद्यादानं च देहि मे विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं च मम गुरु रूपं देहि जयं देहि यशो देहि द्विषो देहि दीर्घमायुर्धनं धान्यं सौमङ्गल्यं सुपुत्रतां देहि मे देवि सुप्रीते पशुरत्नानि सम्पदः ऋणरोगारिदारिद्र्यपापक्षुतपमृत्यवः